श्रीरामरक्षास्तोत्रम् अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य भुतकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीतासक्तिः श्रीमद् हनुमान्कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुं धृतशरधनुषं भद्रपद्मासनस्थं पेतं वासोवसानम् नवकमलदलस्पध्यनेत्रं प्रसन्नम् वामाङ्कारूढा सीतामुखकमलमिलल्लोचनं नीरलाभम् नालङ्कारदीप्तं धरतमुरुजटामण्डलं रामचन्द्रम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं एक पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम् जानकीलक्ष्मणोपेतम् जटामुकुटमण्डितम् सासितूणतनुर्भाण पाणिं नक्तं चरान्तकम् स्वलीलया जगद्रातुम् आविर्भूतम् अजं विभुम् रामरक्षाम् भटेत्प्राज्ञः पापघ्निं सर्वकामदम् शिरोमे राघवः पातु फालम् दशरथात्मजः कौसल्येयो दृशौ पातु विश्वामित्रः प्रियश्रुती भ्रोणम् पातुमखत्रात मुखं सौमित्रिवत्सलः जिह्वां विद्यानिः पातु कण्ठम् भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्ने सकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनीहनुमत्प्रभुः ऊरू रघूत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतु कृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणश्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेताम् रक्षां यः सुकृती भटेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणः छद्मचारिणः न द्रष्टुमपि रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत्तस्य करस्ताः सर्वसिद्धयः वज्रपञ्जरनामेदम् यो रामकवचम् स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आधिष्ठवान्यथा स्वप्ने रामरक्षामि माम् हरः तथा लिखितवान् प्रातः प्रबुद्धोऽभुतकौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानाम् रामः स्त्रीमांसनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथौ स्यौतौ भ्रातरौ रामलक्ष्मणौ सरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायेताम् नो रघूत्तमौ आत्तसज्याधनुषा विशुस्पृशावक्षया सुगनिषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी धरो युवाम् गच्छन्मनोरथोऽस्माकम् रामः पातु स लक्ष्मणः रामो दाशरथिः शूरो लक्ष्मणानुसरो बली काकुत्सः पुरुषः पूर्णः कौसल्येयो रघूत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि च पन्नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दूर्वादलश्यामम् पद्माक्षम् पीतवाससं स्तुवन्ति नामभिद्दिव्यैः न ना ते संसारिणो नरः लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिम् वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाधाय नाधाय सीतायाः पतये नमः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाधायनाधाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रत राम राम श्रीराम रामरणकर्कश राम राम श्रीराम रामशरणं भव राम राम श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये मातो रामो मत्पिता रामचन्द्रः स्वामी रामो मत्थखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मसां पुरतो मारुतिर्यस्य वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरम् राजीवनेत्रं रघुवंश नाथम् कारुण्यरूपं करुणाकरन्तम् श्रीरामचन्द्रशरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वा नरयोधमुख्यम् श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्यः कविताशाखाम् वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनम् भवबीजानाम् मार्जनम् सुखसम्पदाम् तर्जनम् यमदूतानाम् राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामम् रमेशम् भजे रामेणाभिहता निशाचरसमू रामाय तस्मै नमः रामान्नास्ति परायणम् परतरम् रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः श्रीराम राम रामेति रमे रामे, रामे, रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम परानने श्रीराम राम रामेति रमे रामे, रामे, रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीरामरक्षास्तोत्रम् सम्पूर्णम्